ॐ नमो भगवते वासुदेवाय। अथ त्रयोविंशोऽध्यायः। मैत्रेय उवाच। पितृभ्यां प्रस्थिते साध्वी पतिमिङ्गितकोविदा नित्यं पर्यचरत्प्रीत्या भवानीव भवं प्रभुं विस्रम्भेनात्मशौचेन गौरवेण दमेन च शुश्रूषया सौहृदेन वाचा मधुरया च भोः विसृज्य कामं दम्भं च द्वेषं लोभमघं मदम् अप्रमत्तोद्यता नित्यं तेजीयान् स मतोऽसयत् स वै देवर्षिवर्यस्तां मानवीं समनुव्रतां दैवात् गरीयसः पत्युरासासानां महाशिषः कालेन भूयसा क्षामां कर्षितां व्रतचर्यया प्रेमगद्गदया वाचा पीडितः कृपया ब्रवीत् कर्दम उवाच तुष्टोऽहमद्य तव मानविमानदायाः शुश्रूषया परमया परया च भक्त्या यो देहिनामयमतीव सुहृत् स्वदेहो नावेक्षितः समुचितः क्षपितुं मदर्थे ये मे स्वधर्मनिरतस्य तपः समाधि विद्यात्मयोगविजिता भगवत्प्रसादाः तानेव ते मदनुसेवनया वरुद्धान् दृष्टिं प्रपश्य वितराम्यभयान् शोकान् अन्ये पुनर्भगवतो भ्रुव उद्वृजिम्भ विभ्रंसितार्थरचनाः किमुरुक्रमस्य सिद्धासि भुङ्क्ष्व विभवान् निजधर्मदोहान् दिव्यान्नरैर्दुरधिगान् नृपविक्रियाभिः एवं ब्रुवाणमबलाखिलयोगमाया विद्या विचक्षणमवेक्ष्य गताधिरासीत् सम्प्रश्रय प्रणय विह्वलया गिरे सद् व्रीडावलोकविलसद्धसिताननाः देवहूतिरुवाच राद्धं बत द्विजवृषैतदमोघयोग मायाधिपे त्वयि विभो तदवैमि भरतः यस्तेभ्यधायि समयः सकृदङ्गशङ्गो भूयाद्गरीयसि गुणः प्रशवः सतीनां तत्रेति कृत्यमुपशिक्ष्य यथोपदेशं येनैष मे कर्षितोऽतिरिरंशयात्मा सिद्ध्येत ते कृतमनो भवधर्षिताय दीनस्तदीश भवनं सदृशं विचक्ष्व मैत्रेय उवाच प्रियायाः प्रियमन्विच्छन् कर्दमो योगमास्थितः विमानं कामगङ्क्षत्तस्तर्ह्येवाविरचीकरत् सर्वकामदुघं दिव्यं सर्वरत्नसमन्वितं सर्वर्ध्युपचयोदर्कं मणिस्तम्भैरुपस्कृतं दिव्योपकरणोपेतं सर्वकालसुखावहं पट्टिकाभिः पताकाभिर्विचित्राभिरलङ्कृतं स्रग्भिर्विचित्रमाल्याभिर्मञ्जुषिञ्जत्षडङ्घ्रिभिः दुकूलक्षौमकौशेयैर्नानावस्त्रैर्विराजितम् उपर्योपरि विन्यस्त निलयेशो पृथक् पृथक् क्षिप्तैः कशिपुभिः कान्तं पर्यङ्कव्यजनासनैः तत्र तत्र विनिक्षिप्त नानाशिल्पोपशोभितं महामरकतस्थल्या जुष्टं विद्रुमवेदिभिः द्वाःशु विद्रुमदेहल्या भातं वज्रकपाटवत् शिखरेष्विन्द्रनीलेशो हेमकुम्भैरधिसृतं चक्षुष्मत्पद्मरागाग्र यैर्वज्रभित्तिषु निर्मितैः जुष्टं विचित्रवैतानैर्महार्हैर्हेमतोरणैः हंसपारावतव्रातैस्तत्र तत्र निकूजितं कृत्रिमान्मन्यमानैः स्वा नधिरुह्याधिरुह्य च विहारस्थानविश्राम संवेशप्राङ्गनाजिरैः यथोपजोसंरचितैर्विस्मापनमिवात्मनः ईदृग्गृहं तत्पश्यन्तीं नातिप्रीतेन चेतसा सर्वभूताशयाभिज्ञः प्रावोचत्कर्दमः स्वयं निमज्ज्यास्मिन् हृदे भीरु विमानमिदमारुह
इदं शुक्लकृतं तीर्थ मासे सांयापकं नृणां सा तद्भर्तुः क्षमादाय वचः कुवलये क्षणा सरजं बिभ्रति वाशो वेनिभूतांश्च मूर्धजान् अङ्गं च मलपङ्केन सञ्छन्नं सबलस्तनम् आविवेश सरस्वत्याः सरः शिवजलाशयम् शान्तः सरसिवे स्मस्थाः शतानि दशकन्यकाः सर्वाः किशोरवयसो तदर्शोत्पलगन्धयः तान् दृष्ट्वा सहसोत्थाय प्रोचुः प्राञ्जलयः स्त्रियः वयं कर्म करिस्तुभ्यं साधिनः करवाम किं स्नानेन तां महार्हेण स्नापयित्वा मनस्विनीं दुकूले निर्मले नूत्ने ददुरस्यै च मानदाः भूषणानि परार्ध्यानि वरीयांसे द्युमन्ति च अन्नं सर्वगुणोपेतं पानं चैवामृताशवम् अथादर्शे स्वमात्मानं स्रग्विनं विरजाम्बरं विरजं कृतस्वस्त्ययनं कन्याभिर्बहुमानितं स्नातं कृतशिरः स्नानं सर्वाभरणभूषितं निष्कग्रीवं वलयिनं कूजत्काञ्चननूपुरम् श्रोण्योरध्यस्तया काञ्च्या काञ्चन्या बहुरत्नया हारेण च महार्हेण रुचकेन च भूषितं सुदता शुभ्रुवाश्लक्ष्ण स्निग्धापाङ्गेन चक्षुषा पद्मकोशस्पृधा नीलैरलकैश्च लसन्मुखं यदा सस्मार ऋषभ मृषीणां दयितं पतिं तत्र चास्ते सहस्रेभिर्यत्रास्ते स प्रजापतिः भर्तुः पुरस्तादात्मानं स्त्रीसहस्रवृतं तदा निशाम्य तद्योगगतिं संशयं प्रत्यपद्यत स तां कृतमलस्नानां विभ्राजन्तीमपूर्ववत् आत्मनो बिभ्रतीं रूपं संवीतरुचिरस्तनीं विद्याधरी सहस्रेण सेव्यमानां सुवाससं जातभावो विमानं तदारोहयदमित्रहन् तस्मिन्नलोक्तमहिमा प्रिययानुरक्तो विद्याधरेभिरुपचीर्ण वपुर्विमाने बभ्राज उत्कचकुमुद्गणवानपीच्यस्ताराभिरावृत इवोडुपतिर्नभस्थः तेनाष्टलोकपविहारकुलाचलेन्द्र द्रोणीष्वनङ्गसखमारुतसौभगाशु सिद्धैर्नुतोद्युधुनिपात शिवस्वनाशु रेमे चिरं धनदवल्ललनावरूथि वैश्रम्भके सुरशने नन्दने पुष्पभद्रके मानसे चैत्ररथ्ये च सरे मे रामया रतः भ्राजिष्णुना विमानेन कामगेन महीयसा वैमानिकानत्यशेत चरल्लोकान् यथा निलः किन्दुरापादनं तेषां पुंसामुद्दाम चेतसां यैराश्रितस्तीर्थपदश्चरणो व्यसनात्ययः प्रेक्षयित्वा भुवो गोलं पत्न्यै यावान् स्वसंस्थया बहवाश्चर्यं महायोगी स्वाश्रमाय न्यवर्तत विभज्य नवधात्मानं मानवीं सुरतोत्सुकां रामां निर्मयन् रेमे वर्षपूगान् मुहूर्तवत् तस्मिन् विमान उत्कृष्टां शय्यां रतिकरीं श्रिता न चाबुध्यत तं कालं पत्यापीच्येन सङ्गता एवं योगानुभावेन दम्पत्यो रममाणयोः शतं व्यतीयुः शरदः कामलालसयोर्मनाक् तस्यामाधत्तरेतस्तां भावयन्नात्मनात्मवित् नोधा विधाय रूपं स्वं सर्वसङ्कल्पविद्विभुः अतः शासु सुवे सद्यो देवहूतिः स्त्रियः प्रजाः सर्वास्ताश्चारु सर्वाङ्ग्यो लोहितोत्पलगन्धयः पतिं सा प्रव्रजिष्यन्तं तदा लक्ष्यो सती सती स्मयमाना विक्लवेन हृदयेन विदूयता लिखन्त्यधोमुखी भूमिं पदानघमनिश्रिया उवाच ललितां वाचं निरुध्याश्रुकलां शनैः देवहूतिरुवाच सर्वं तद् देवहूतिरुवाच सर्वं तद्भगवान् मह्यमुपोवाह प्रतिश्रुतम् अथापि मे प्रपन्नाया
अभयं दातुमर्हसे ब्रह्मन् दुहितृभिस्तोभ्यं विमृग्याः पतयः समाः कश्चित् स्यान्मे विशोकाय त्वयि प्रव्रजिते वनम् एतावतालङ्कालेन व्यतिक्रान्तेन मे प्रभो इन्द्रियार्थप्रसङ्गेन परित्यक्तपरात्मनः इन्द्रियार्थेषु सज्जन्त्या प्रसङ्गस्त्वयि मे कृतः अजानन्त्या परं भावं तथाप्यस्त्वभयाय मे सङ्गो यः संसृतेर्हेतो रसत्सु विहितो धिया स एव साधुषु कृतो निःसङ्गत्वाय कल्पते नेह यत्कर्म धर्माय न विरागाय कल्पते न तीर्थपदसेवायै जीवन्नपि मृतो हिषः साहं भगवतो नूनं वञ्चिता मायया दृढं यत्त्वां विमुक्तिदं प्राप्य न मुमुक्षेय बन्धनात्। ओम जय जय श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे कापिलेयोपाख्याने त्रयोविंशोत्सवः। श्रीकृष्णार्पणमस्तु।